नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म अद्य वयम् ईश्वरदत्तस्य धूर्तवीट संवाद इत्याख्यस्य नाटकस्य 22 भागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। धूर्तवीट संवादः कीदृशं काव्यं भवति? दृश्य काव्यम् अथवा रूपकम्। रूपकस्य कस्मिन् भेदे धूर्तवीट संवादः अंतर्भवति? भाणे धूर्तवीट संवाद ग्रंथं कः व्यरचयत्? ईश्वरदत्तः। धूर्तवीट संवादः इति ग्रंथः कस्य प्रकरण संबद्धः भवति? वैशिक प्रकरण संबद्धः भवति। धूर्तवीट संवादे नाट्यशास्त्रस्य कः अंशः नास्ति? नान्दी। धूर्तवीट संवादे कस्य पुरस्य वर्णना अस्ति? कुसुमपुरस्य। धूर्तवीट संवादे शृंगाराचार्यत्वेन कः ख्यातः आसीत्? दत्तकः न तु वात्स्यायनः। अद्य एतावत् पर्यन्तं 22 भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः 23 भागस्य विषये वयम् आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।